लोकतन्त्रस्य महापर्व प्रवर्तमानमस्ति। एतावता लोकसभानिर्वाचनस्य पञ्चमचरणेषु मतदानं सम्पन्नम्। अधुना च 2 चरणे अवशिष्टे स्तः। जनाः विकसितभारताय भव्यभारतनिर्माणाय च मतदानं कुर्वन्ति। एतस्मिन्नेव प्रसङ्गे देशस्य विविधभागेषु संस्कृतभाषिणः मतदातारः अपि मतदानं कृतवन्तः। केचन तु विदेशेभ्यः केवलं मतदानार्थं भारतम् आगतवन्तः सन्ति। अवलोकयामः कतिपयानां मतदातॄणां कथनम्। अहं सुदृढ भारत निर्माणाय राष्ट्रप्रेमिणां कृते मतदानं कृतवान्। मतदानम् एकं पवित्रं कर्तव्यम् इति सर्वत्र उच्यमानम् अस्ति। अतः अहं तद् पालितवान् अस्मि इति मम गर्वः अस्ति। सम्यक् रीत्या विचिन्त्य राष्ट्रहितार्थं, राष्ट्ररक्षणार्थम्, अस्माकं हितार्थम् अपि च संस्कृतस्य हितार्थं मतदानं तु कर्तव्यम् एव। पदमेकं राष्ट्रहिताय प्रति। जयतु संस्कृतं, जयतु भारतम्। समग्र विश्वे प्रख्यातस्य लोकतन्त्रस्य महापर्व इत्युक्ते निर्वाचनं यदा प्रचलति तदा बहुदूरात् केनडातः आगत्य अत्र भारते मतदानं कर्तुम् अहं शक्तवान् इति मम सौभाग्यम्। केनापि सम्यक् एव उक्तं, मतदानं महादानम् अवश्यं करणीयं। तत् देशहितार्थं, लोकहितार्थं राष्ट्रं जागरयाम वयम्।